नाथ शिवपञ्चानन ध्यानम् प्रालेयाचलमिदुकुन्दधवलं गोक्षीरफेन प्रभम् भस्माभयङ्गमनङ्गदेहदहनज्वालावलिलोचनम् विष्णुब्रह्ममरुदगणार्चितपदं चार्ग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थानोमुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलम् भ्रुवीक्षेपकटाक्षवीक्षणलसत्संसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् श्यामवर्ताग्नितटितप्रतप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुधूतिफालपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनधूतिनिभं व्यावर्तिपिङ्गेक्षणम् कर्णोदभासितभोगिमस्तकमणिप्रोत्फुल्लदष्ट्राङ्कुरम् सर्पप्रोतकपालमिन्दुशकलव्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परम् वन्दे पञ्चममीश्वरस्य वदनं खं व्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिदुकुन्दधवलं गोक्षीरफेन प्रभम् भस्माभयङ्गमनङ्गदेहदहनज्वालावलिलोचनम् विष्णुब्रह्ममरुदगणार्चितपदं चार्ग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थानोमुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलम् भ्रुवीक्षेपकटाक्षवीक्षणलसत्संसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् श्यामवर्ताग्नितटितप्रतप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुधूतिफालपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं
पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनधूतिनिभं व्यावर्तिपिङ्गेक्षणम् कर्णोदभासितभोगिमस्तकमणिप्रोत्फुल्लदष्ट्राङ्कुरम् सर्पप्रोतकपालमिन्दुशकलव्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओंकारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खं व्यापि तेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिदुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभयङ्गमनङ्गदेहदहनज्वालावलिलोचनम् विष्णुब्रह्ममरुदगणार्चितपदं चार्ग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थानोमुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलम् भ्रुवीक्षेपकटाक्षवीक्षणलसत्संसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् श्यामवर्ताग्नितटितप्रतप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुधूतिफालपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनधूतिनिभं व्यावर्तिपिङ्गेक्षणम् कर्णोदभासितभोगिमस्तकमणिप्रोत्फुल्लदष्ट्राङ्कुरम् सर्पप्रोतकपालमिन्दुशकलव्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओंकारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खं व्यापि तेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः
प्रालेयाचलमिदुकुन्दधवलं गोक्षीरफेन प्रभम् भस्माभयङ्गमनङ्गदेहदहनज्वालावलिलोचनम् विष्णुब्रह्ममरुदगणार्चितपदं चार्ग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थानोमुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलम् भ्रुविक्षेपकटाक्षवीक्षणलसत्संसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् श्यामवर्ताग्नितटितप्रतप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुधूतिफालपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनधूतिनिभं व्यावर्तिपिङ्गेक्षणम् कर्णोदभासितभोगिमस्तकमणिप्रोत्फुल्लदष्ट्राङ्कुरम् सर्पप्रोतकपालमिन्दुशकलव्याकीर्णशेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परम् वन्दे पञ्चममीश्वरस्य वदनं खं व्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिदुकुन्दधवलं गोक्षीरफेन प्रभम् भस्माभयङ्गमनङ्गदेहदहनज्वालावलिलोचनम् विष्णुब्रह्ममरुदगणार्चितपदं चार्ग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थानोमुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलम् भ्रुविक्षेपकटाक्षवीक्षणलसत्संसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् श्यामवर्ताग्नितटितप्रतप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुधूतिफालपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः।
कालाभ्रभ्रमराञ्जनधूतिनिभं व्यावर्तिपिङ्गे क्षणम् कर्णोदभासितभोगिमस्तकमणिप्रोत्फुल्लदष्ट्राङ्कुरम् सर्पप्रोतकपालमिन्दुशकलव्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओंकारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खं व्यापि तेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिदुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभयङ्गमनङ्गदेहदहनज्वालावलिलोचनम् विष्णुब्रह्ममरुदगणार्चितपदं चार्ग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थानोमुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलम् भ्रुवीक्षेपकटाक्षवीक्षणलसत्संसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् श्यामवर्ताग्नितटितप्रतप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुधूतिफालपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः कालाभ्रभ्रमराञ्जनधूतिनिभं व्यावर्तिपिङ्गे क्षणम् कर्णोदभासितभोगिमस्तकमणिप्रोत्फुल्लदष्ट्राङ्कुरम् सर्पप्रोतकपालमिन्दुशकलव्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओंकारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खं व्यापि तेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः प्रालेयाचलमिदुकुन्दधवलं गोक्षीरफेनप्रभं
भस्माभयङ्गमनङ्गदेहदहनज्वालावलिलोचनम् विष्णुब्रह्ममरुदगणार्चितपदं चार्ग्वेदनादोदयम् वन्देऽहं सकलं कलङ्करहितं स्थानोमुखं पश्चिमम् गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुकण्ठस्थलम् भ्रुवीक्षेपकटाक्षवीक्षणलसत्संसक्तकर्णोत्पलम् स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतम् वन्दे याजुषवेदघोषजनकं वक्त्रं हरस्योत्तरम् श्यामवर्ताग्नितटितप्रतप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुधूतिफालपिङ्गलजटाभारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं सुलीनः कालाभ्रभ्रमराञ्जनधूतिनिभं व्यावर्तिपिङ्गेक्षणम् कर्णोदभासितभोगिमस्तकमणिप्रोत्फुल्लदष्ट्राङ्कुरम् सर्पप्रोतकपालमिन्दुशकलव्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य वदनं चाथर्ववेदोदयम् व्यक्ताव्यक्तनिरूपितं च परमं षट्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं वन्दे पञ्चममीश्वरस्य वदनं खं व्यापितेजोमयम् एतानि पञ्चवदनानि महेश्वरस्य ये कीर्तयन्ति पुरुषः सततं प्रदोषे गच्छन्ति ते शिवपुरीं रुचिरैर्विमानैः क्रीडन्ति नन्दनवने सह लोकपालैः।